राधे कृष्ण। ओम श्री गुरुभ्यो नमः। नारायणीयं दशकं नंबर 88 संतानगोपाल चरित्रम। ट्यून फर्स्ट श्लोक सान्द्रा 1, सेकेंड कल्यतां, थर्ड मोक्षार्थी, फोर्थ टू 12th श्लोक वरैक्कुम सान्द्रा 1। प्रागेवाचार्यपुत्र हृदि निशमनया स्वीय सट्शूनुवीक्षा काङ्क्षन्त्या माधुरुक्त्या सुतलभुवि बलिं प्राप्यते नाचितस्त्वं दातुशापातिरन्यान्वितकशिपु भवान् सौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपथमनयताः पूर्वपुत्रान् मरीचेः। श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुग्रहीतु कामो मिथिलां प्रापिततापसैः समेतः। गच्छन्तु मूर्तिरूपयोर्युगपन्निकेतम् एकेन भूरि विभवैर्विहितोपचारः अन्येन तद्धिनभृतैश्च फलौ धनाढ्यैः तुल्यं प्रसेदित तदा च मुक्तिपाभ्याम्। भूयोधर्भारवत्यां द्विजतनयमृतिं तत्प्रलाभान् अपि त्वं को वा दैवं निरुन्ध्यात् इति किल कथयन् विश्ववोढाप्यसोढाः। जिष्णोर्गर्भं विनेतुं त्वयमनुजतिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुं परमतमपद प्रेक्षणेनेति मन्ये। नष्टा अष्टास्य पुत्राः पुनरपि तव धूपेक्षया कष्टवातः स्पष्टो जातो जनानाम् अत ततवसरे भारकामारपार्थः। मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यप्ररोदं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपकृतसुतस्सन्निवेक्ष्ये कृशार्दुम्। माणिसत्त्वामपृष्ट्वा द्विजनिलयगतो भानजालैर्महास्त्रैः रुन्दानसूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे। यां यामैन्द्रीं तदान्यास् सुरवरनगरी विद्यया साध्य सत्यो मोगोद्योगः पतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत्। सार्धं तेन प्रभीचीं दिशमतिज विना स्यन्दनेनापि यातो लोकालोकं व्यतीतस्तिमिरपरमथो चक्रधाम्ना निरुन्धन्। चक्रांशु क्लिष्टदृष्टिं स्थितमतविजयं पश्य पश्येति वारां पारे त्वं प्राददर्श किमपि हि तमसां दूरदूरं पदं ते। तत्रासीनं भुजङ्गाधिपशयनतले दिव्यभूषायुधाद्यैः आवीतं पीतचेलं प्रतिनवजरत श्यामलं श्रीमदङ्गम्। मूर्तीनामीशितारं परमिह तिसृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमितक्षेमरूपम्। युवा मामेव त्वावत् इक विवृतान्तर्हिततया विभिन्नौ सन्त्रष्टुं स्वयमहमहर्षं द्विजसुतान्। न ये तन्त्राकेनान् इति खलु वितीर्णान् पुनरमून् विजायादायाताः प्रणुतमहिमां पाण्डुजनुषा। एवं नानाविहारैः जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् नीजानो यज्ञभेतैरतुलविहृतिभिः प्रीणयन्नेन नेत्राः। भूपारक्षेपदम्भान् पदकमलजुषां मोक्षनायावतीर्णः
पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजता रूषितस्त्वं विलासीः प्रायेण द्वारवध्याम् अवृतदयितदा नारदस्त्वत्र साद्रः तस्माल्लेभे कदाचित् खलु सुकृतनिधिस्त्वत्पिता तत्त्वबोधम् भक्तानामग्रयायी स च खलु मतिमात् उद्धवस्त्वत्त एव प्राप्तो विज्ञानसारम् स किल जनहिता यातु नास्ते पदर्याम् सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिभिरदुलै आश्रमै योगवेदैः आर्तिं तीत्वा समस्ताम् अमृतपदमगुः सर्वतः सर्वलोकाः सर्वं विश्वाति साङ्ख्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द राधे कृष्ण।